Please like, share, and comment. Like to show your support. Comment below. We would love to hear your thoughts. Share this video with friends who might enjoy it too. Subscribe and turn on notifications so you never miss an update. Your support means a lot for us. Thank you. इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अवदत् यत् पूर्वभारतं देशस्य विकासस्य यन्त्रम् अस्ति। ओडिशा च अस्य महत्वपूर्णः भागः अस्ति इति। राजनैतिकदलानि देहलीनगरे विधानसभा निर्वाचनस्य प्रचाराभियाने तीव्रतां भजन्ते। श्वः मौनी अमावास्यायाः दृष्ट्या प्रयागराजनगरस्य महाकुम्भमेलायां विस्तृता व्यवस्था कृतास्ति। भारतदेशेन श्रीलङ्कायाः नौसेनाद्वारा धीवरसम्बद्धप्रकरणे गुलिकाप्रहारस्य निन्दा कृता। अपि च सम्पूर्णे बांग्लादेशे रेलसेवाः स्थगिताः सन्ति, यतोहि रेलकर्मचारिणः अनिर्दिष्टकालीयं कार्यावरोधात्मकम् आन्दोलनं कुर्वन्तः सन्ति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य समुदीरितवान् यत् भारतदेशः कोटिशः जनानाम् आकांक्षाभिः विकासपथे अग्रसरो वर्तते। श्रीमोदी भुवनेश्वरनगरे उत्कर्ष ओडिशा मेक इन ओडिशा कॉन्क्लेव इत्यस्य उद्घाटनानन्तरं जनसमूहं सम्बोधयन् आसीत्। उत्कर्ष ओडिशा इति ओडिशा सर्वकारेण आयोजितं प्रमुखं वैश्विक निवेश शिखर सम्मेलनम् अस्ति। प्रधानमन्त्री प्राबल्येन प्रतिपादितवान् यत् AI इति पदं कृत्रिम बुद्धिमत्तायै अस्ति, परम् अस्मत्कृते एस्पायरेशन ऑफ इंडिया इति भावात्मकः अस्ति। भारतस्य आकांक्षाः चेत्येतयोः द्वयोः अर्थयोः प्रतिपत्तिः विदधाति, यो हि देशस्य शक्तिरूपेण संस्थितः अस्ति। आज भारत विकास के ऐसे पथ पर चल रहा है जिसको करोड़ों लोगों की एस्पिरेशंस ड्राइव कर रही है। एआई का युग है, आर्टिफिशियल इंटेलिजेंस ही इसकी चर्चा है, लेकिन भारत के लिए तो एआई सिर्फ नहीं, एस्पिरेशन ऑफ इंडिया हमारी ताकत है। और एस्पिरेशन तब बढ़ती है जब लोगों की नीड्स पूरी होती है। बीते दशक में करोड़ों देशवासियों को एम्पावर करने का लाभ आज देश को दिख रहा है। ओडिशा राज्यं शीघ्रमेव औद्योगिक विकासस्य प्रतीकं भविष्यति, यत् एकस्मिन् समये कल्पनातीतम् आसीत्। प्रधानमन्त्री प्रावोचत् यत् भारतं विश्वस्य तृतीयं बृहत्तमम् अर्थव्यवस्था निर्मातुं ओडिशा राज्यस्य भूमिका अति महत्वपूर्णा अस्ति इत्यपि निवेदितवान्। श्रीमोदी अवदत् यत् ओडिशा राज्यस्य अथ राज्यजनानां च क्षमतायां तस्य विश्वासः अस्ति, येन ओडिशा राज्यं सर्वेषु राज्येषु द्रुतगत्या वर्धमानेषु अर्थव्यवस्थासु अन्यतमं भविष्यति। निवेशकान् सम्बोधयन् प्रधानमन्त्री ओडिशा राज्ये सूक्ष्म लघु मध्यमोद्योग संस्थानां यूनां नवोद्योगिनां शोध अथ नवाचार क्रियाकलापानां च समर्थनं कर्तुं निवेशकेभ्यः उद्योगपतिभ्यश्च आवाहनम् अकरोत्। सः एतेषु क्षेत्रेषु खाद्य प्रसंस्करणं, जीवाश्मतैल रसायनं, मत्स्यायनं, सूचना प्रौद्योगिकी, वस्त्रोद्योगम्, उत्खननं चेत्येतानां क्षेत्राणां परिगणितः। श्रीमोदी अनुसन्धानस्य, नवाचारस्य च जीवन्त व्यवस्थायाः निर्माणाय सर्वकारस्य प्रतिबद्धतां पुनः प्रतिपादितवान्। अपि च उद्यमान् अस्मिन् प्रयासे सर्वकारेण सह उद्योगान् सहयोगं कर्तुम् आमन्त्रितवान् इति। सरकार देश में रिसर्च से जुड़ा एक बहुत वाइब्रेंट इकोसिस्टम बना रहा है। इसके लिए एक स्पेशल फंड भी बनाया गया। इंटर्नशिप और स्किल डेवलपमेंट के लिए एक स्पेशल पैकेज घोषित किया गया है। इसमें भी इंडस्ट्री खुलकर आगे आए, सरकार के साथ मिलकर काम करे, ये सभी की अपेक्षा है। जितना बड़ा और बेहतरीन भारत का रिसर्च इकोसिस्टम होगा, हमारी इंडस्ट्री को इससे सीधा फायदा होगा।
प्रधानमन्त्री उक्तवान् यत् 21 शताब्द्याम् ओडिशा राज्यम् अस्य समृद्ध ऐतिह्यस्य पुनरुद्भवनं करोति, अपि च वाणिज्यक्षेत्रे सांस्कृतिकक्षेत्रे च सम्बन्धान् निर्मातुम् आसियान देशानां रुचिमपि आरेखितवान्। यथायथं दिल्लीप्रदेशस्य मतदानस्य दिनाङ्कः आसन्नः जायमानोऽस्ति। राष्ट्रिय राजधान्यां राजनैतिक संघर्षः तीव्रतां भजते। 70 सदस्यानां दिल्ली विधानसभा निर्वाचनस्य प्रचारः सजवं प्रचलति। भाजपादलस्य वरिष्ठः नेता तथा केन्द्रीय गृहमन्त्री अमित शाहः अद्य बदरपुर कस्तूरबा नगर निर्वाचनक्षेत्रयोः मार्गीय सभां कुर्वन् अस्ति। श्री शाहः कालकाजी क्षेत्रे जनसभाम् अपि सम्बोधयति। भाजपेति दलेन अद्य सांसद मनोज तिवारी इत्यनेन गीतम् अपि चैकं निर्वाचन प्रचार गीतं लोकार्पितम्, यत् दलस्य निर्वाचन घोषणापत्रस्य विभिन्नान् पक्षान् प्रतिबिम्बयति। आम आदमी दलस्य राष्ट्रिय संयोजकः अरविन्द केजरीवालः अद्य सायंकाले घोंडा करावल नगरयोः जनसभां करोति। आपदलस्य वरिष्ठः नेता तथा पंजाब राज्यस्य मुख्यमन्त्री भगवन्त मान अपि मार्गीय सभां कृत्वा नगरस्य विभिन्नेषु भागेषु जनसभाः सम्बोधयिष्यति। स्वस्याः सार्वजनिक सभायाः प्राक् कांग्रेस दलस्य वरिष्ठः नेता राहुल गान्धी अद्य गोल मार्केट इति क्षेत्रे वाल्मीकि मन्दिरे प्रार्थनां कृतवान्। हरिजन बस्ती इत्यत्र स्थानीय जनान् अपि मिलितवान्। सः अद्य सायंकाले पड़पड़गंज ओखला विधानसभा क्षेत्रयोः जनसभां सम्बोधयिष्यति। संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। अथ महाकुंभ वार्ताः। इदानीं महाकुंभ मेलायाः वार्ताः। उत्तरप्रदेश सर्वकारः भक्तानां सुरक्षां सुनिश्चेतुं श्वः मौनी अमावस्यायाः दृष्ट्या प्रयागराज नगरस्य महाकुंभे सुरक्षा व्यवस्थां महत्वपूर्णरूपेण वर्धितवान् अस्ति। सर्वकारेण सप्तस्तरीया सुरक्षा व्यवस्था कार्यान्वितास्ति। महाकुंभक्षेत्रं नो वीआईपी इति क्षेत्रत्वेन निर्दिष्टम् अस्ति। अस्माकं वार्ताहरः सूचितवान्। सुरक्षां संरक्षाञ्च सुनिश्चेतुम् अर्धसैनिकबलानि समेत्य 50,000 आरक्षकाः अपि नियोजिताः सन्ति। आरक्षक महानिरीक्षकः राजीव नारायण मिश्रः अवदत् यत् संगम इत्यत्र जलस्य अधः क्रियायाः निरीक्षणार्थं प्रथमवारं जलान्तरगामिनः ड्रोन्स इति उपकरणानि नियुक्तानि सन्ति। उत्तरप्रदेश सर्वकारः मौनी अमावस्यायां प्रायः 10 कोटि भक्तानां जनसम्मर्दं प्रतीक्षते। उत्तरप्रदेशे अद्य बागपत नगरे भगवान् आदिनाथस्य निर्वाण लड्डू उत्सवम् इत्यस्य अस्थायी मञ्चस्य पतनेन जाते साम्मर्दिक ऊहापोहे च न्यूनातिन्यूनं 7 जनाः मृताः, 45 अधिकाः जनाः व्रणिताः च अभवन्। यदा भक्ताः धार्मिक समारोहे भागं ग्रहीतुं मञ्चम् आरूढवन्तः तदा एषा घटना घटिता। येन स्थले अराजकता आतङ्कश्च अभवत्। सम्मर्दे बहवः ग्रामीणाः व्रणिताः इति वार्ताहरैः सूचितम्। बागपत मंडल दण्डाधिकारिणी अस्मिता लाल इत्येषा सूचितवती यत् साम्प्रतं यावत् 7 जनाः मृताः, 45 व्रणिताः जनाश्च वरौत नगरस्य विभिन्नेषु चिकित्सालयेषु उपचाराय सन्तीति। आज जैन समाज का एक कार्यक्रम था बड़ौत में सीपीएल स्कूल में, जो पिछले 30 सालों से हर साल होता है। और यहाँ पे एक वुडन स्ट्रक्चर था जो कोलैप्स हो गया और अराउंड 40 लोग जो हैं वो घायल हुए हैं और उन सभी को हॉस्पिटल पहुंचा दिया गया है और 20 लोगों का प्रथम उपचार करके उनको घर भेज दिया गया है। बाकी 20 लोगों का उपचार अभी चल रहा है। सम्पूर्णे बांग्लादेशे रेलसेवाः स्थगिताः सन्ति, यतोहि साम्प्रतिकाः कर्मचारिणः सेवानिवृत्तेः अनन्तरं विशेषलाभार्थम् अनिर्दिष्टकालीयम् आन्दोलनं कुर्वन्तः सन्ति। सोमवासरे मध्यरात्रौ रेल अधिकारिणां, रेलयानचालकानां, सहायककर्मचारिणां च संघस्य मध्ये वार्तालापः असफलः अभवत्। श्वः नवदिल्ल्याः विजय चौक इत्यत्र बीटिंग रिट्रीट इति समारोहः भविष्यति। एकस्मिन् वक्तव्ये रक्षामन्त्रालयः अवदत् यत् अस्मिन् वर्षे 30 प्रदर्शनानि सेना, नौसेना, वायुसेना, केन्द्रीय सशस्त्र आरक्षबलस्य च वाद्यवृन्दानां भविष्यति, येन प्रेक्षकाणां, श्रोतॄणां च सम्मोहनं भविष्यति। अस्मिन् समारोहे राष्ट्रपतिपदासीना द्रौपदी मुर्मुः, उपराष्ट्रपतिः जगदीप धनखड़ः, प्रधानमन्त्री नरेन्द्र मोदी, रक्षामन्त्री राजनाथ सिंहः, अन्ये केन्द्रीयमन्त्रिणश्च सम्मिलिताः भविष्यन्ति। भारतदेशेन श्रीलंकायाः नौसेनाद्वारा धीवर सम्बद्ध प्रकरणे गुलिकाप्रहारस्य निन्दा
कृतास्ति। अन्तः 29-वर्षीयाणां महिलानां T20 इति विश्वचषक क्रीडायाम् अद्य अपराह्ने मलेशिया देशस्य क्वालालम्पुर नगरे सुपर 6 इति क्रीडायां भारतं स्कॉटलैंड देशं 150 धावनाङ्कैः पराजयत् इति वार्ताः।